पितृस्तोत्र अर्चितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्ष मारीचयोस्तथा सप्तर्षिणां तथान्येषां तान् नमस्यामि कामदाम् मन्वादीनां च नेतारः सूर्या च नमसौस्तथा सर्वान् पितृनप्यो दधावपि पितृनप्युदधावपि नक्षत्राणां ग्रहाणां च वायग्न्यो द्यावा द्यावापृथिवो व्योश्च तथा नमस्यामि कृताञ्जलि देवर्षिणां जनितुश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कष्पाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् नमस्यामि पितृनमहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगेभ्यः पितृभ्यो यथा मनःस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुज